गाधपातिं मेधपातिं मेधपातिं गाधपातिं गाधपातिं मेधपातिं रुद्रं रुद्रं मेधपातिं गाधपातिं गाधपातिं मेधपातिं रुद्रं गाधपातिमिति गाधापातिं मेधपातिं रुद्रं रुद्रं मेधपातिं मेधपातिं रुद्रञ्जलाशभेषजं रुद्रं मेधपातिं मेधपातिं रुद्रञ्जलाशभेषजं मेधपातिमिति मेधापातिं रुद्रञ्जलाशभेषजं रुद्रं रुद्रञ्जलाशभेषजम् ओके जलाशभेषजमिति जलाशभेषजम् तच्छय्योस्तच्छय्योस्तच्छय्योः सुम्नं सुम्नं शय्योस्तच्छय्योः सुम्नं शय्योः सुम्नं सुम्नं शय्योः शय्योः सुम्नमीमह ईमहे सुम्नं शय्योः शय्योः सुम्नमीमहे सुम्नमीमहे सुम्नं सुम्नमीमहे ईमह